महिमा यस्मिन्निदं यत इदं यदिदं यदस्मात् उत्तीर्णरूपमविपश्यति यत्समस्तं नो दृश्यते च वचसां मनसश्च दूरे यद्भाति चादिमहसे प्रणमामि तस्मै। न स्त्री पुमान् न सुरदैत्यनरादयो न क्लिबं न भूतमपि कर्मगुणादयश्च भूमं स्तमेव सदनाद्यविकार्यनन्तं सर्वं त्वया जगदिदं विततं विभाति। रूपं न तेऽपि बहुरूपवृदात् शक्तिर्नाट्यं तनोषि नटवत्खलु विश्वरङ्गे वर्षाणि ते सरसनाट्यकला विलीना भक्ता अहो सहृदया क्षणवन्नयन्ति। रूपानुसारी खलु नाम ततो बुधैस्त्वं देवीति देव इति चास्यि निगद्यमाना देव्यां तैर्यस उमा कमलातवाग्वा देवे तु षण्मुख उमापतिरच्युतो वा। त्वं ब्रह्मशक्तिरपि धातृरमेशरुद्रैः ब्रह्माण्डसर्गपरिपालन संवृतिश्च राज्ञीव कारयसि शुभ्रो निजाज्ञयैव भक्तेष्वनन्यशरणेषु कृपावती च। माता करोति तनयस्य कृते शुभानि कर्माणि तस्य पतने वृषमेति दुःखं वृद्धौ सुखं च तव कर्मण नापि दुःखं। त्वं हेव कर्मफलदा जगतां विधात्री सर्वत्र वर्षसि दयामत एव वृष्ट्यासिक्तः सुबीज इव वृत्तिमुपैति भक्तः दुर्बीजवद् व्रजति नाशम भक्त एव त्वं निर्गुणाना विषमाना च लोकमातः। सर्वोपरीश्वरी विभाति सुधा समुद्र स्तन्मध्यतः परिवृते विविधैः सुदुर्गैः चत्रायिते त्रिजगतां भवति मणिद्वीपाख्ये शिवे निजपदे हसिताननास्ते। यस्ते पुमानभिददाति आत्ममुच्चैर्यो नाम गायति शृणोति च ते विलज्जः यच्चातनोति वृषमात्मनिवेदनं ते स स्वान्यघानि विदनोति यथा तमूर्खः। त्वां निर्गुणां च सगुणां च पुमान् विरक्तो जानाति किञ्चिदपि नो विषयेषु सक्तः। ज्ञेया भव त्वमिह मे भवतापहन्त्रीं भक्तिं ददस्व वरदे परिपाहि मां त्वम्।